అంతా వేయండి. డిబేట్ చేసుకోండి తల్లిగా చతురస్రాకార మండల హరిద్ర కుంకుమ సింధూర నిధాయ మధ్య పుష్పమాలిక నైవేద్యం పెట్టండి. పంచమోధ్యాయ కథానంతరం నారికేళ నైవేద్యం సమర్పయామి. ఇంకా దోశ సెక్షన్ బిగించాలి, అప్పుడే నిద్రపోతుంది. దోశ సెక్షన్ మంగళం మంగళం సత్యనారాయణ స్వామినే నమః. పంచమోధ్యాయ వ్రతకథానంతరం ఆనంద నీరాజన సమర్పయామి. తీసుకోట్లే కూర్చోండి, ఒక 2 నిమిషాలు అయిపోతుంది. योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अद्यर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वै अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाय प्रसख्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् चक्रराजाय विद्महे महाचक्राय धीमहि तन्नश्चक्रः प्रचोदयात् पाञ्चजन्याय विद्महे पापमानाय धीमहि तन्नः शक्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् आवाहित मंडपस्थित रमा समेत सत्यनारायण स्वामिने नमः वेदोक्त मंत्र पुष्पांजलि समर्पयामि। नैवेद्यं संप्रोक्ष्य
पुराणपुण्डरीकाक्षाय नमः प्रोक्ष्य परिशिक्ष्य रात्रमध्याह्नसन्ध्यायां त्रिमूर्त्यां वेदमात्रं चतुर्विंशतिवल्लरूपीं गायत्री भास्वते नमो नमः सत्यनारायणस्वामिने नमः सुब्रोपहारनैवेद्यं समर्पयामि भवानाय स्वाहा व्यानाय स्वाहा अपानाय स्वाहा भवानाय स्वाहा ब्रह्मणि वात्मा सत्यनारायणस्वामिने नमः नैवेद्यं समर्पयामि सत्यनारायणस्वामिने नमः ताम्बूलं समर्पयामि अंत पैकी लेंడి महामंगलहारति श्रीकांताय कल्याणनिधये नरेष्टिनां श्रीवेंकटनिवासाय श्रीनिवासाय मंगलम् प्रियमेवावरुन्धे श्रीदेवादे पुनर्गिरेस्याः प्रेमोऽभिया सत्करीतो वासः प्रेममेवावरुन्धे नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीमद् रमारमण गोविंद हर नमः पार्वती पतये उमाकांत स्मरणे क्लिंचिपो రాజమండ్రి చేస్తాను చెప్పరా రాజు ఉంగరాలు స్వామి రోల్ గోల్డ్ మార్క్స్ తీసుకోండి బంగారు తీసుకోవాలి వేస్తుంది